व्याख्यानं भवतां सर्वेषां हार्दं स्वागतम्। भवन्तः जानन्ति यत् अद्य सप्तमं व्याख्यानमाला वर्तते। अस्यां व्याख्यानमालायाम् अस्माभिः सह वर्तन्ते कुमार भास्कर वर्मा संस्कृत पुरातन अध्ययन विश्वविद्यालयस्य मान्यः कुलगुरवः तथा च सर्वदर्शन विभागस्य मान्यः विभागाध्यक्षः डॉक्टर रंजीत कुमार तिवारी महोदयः। मुख्यवक्तारूपेण उपस्थिताः वर्तन्ते श्री काजी एन महोदयः, पुनश्च अन्ये विराजमानेभ्यः शोधछात्रेभ्यः पुरातनछात्रेभ्यः च अहं स्वागतं विहरामि। अधुना विलम्बं न कृत्वा कार्यक्रमं कुर्मः। एकेन मङ्गलाचरणेन मङ्गलाचरणं करिष्यति सर्वदर्शन विभागस्य छात्रा संगीता राय। अहं संगीतम् अनुरुन्धे। नमो नमः। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। नमो नमः। संगीताय धन्यवादः। इदानीम् अस्माकं मध्ये विराजमानाः वर्तन्ते व्याख्यानमालायाः मुख्यवक्तारः कृतभूरि परिश्रमः विद्वांसः श्री करजी एन महोदयः। महोदयः केन्द्रीय संस्कृत विश्वविद्यालयस्य एकलव्य परिसरस्य वेदान्त विभागस्य अध्यापकः वर्तन्ते। महोदयेभ्यः सर्वप्रथमं स्वागतं विहरामि। पुनः अनुरुन्धे महोदयाः कृपया कार्यक्रमस्य आरम्भं कुर्वन्तु इति। शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानमखिलाधारमाश्रये भीष्टसिद्धये। अत्र उपस्थितेभ्यः सर्वेभ्यः प्रणामाः। गतदिने मोक्षसाधनानि इति विषयः आरब्धः। 4 साधनानि अत्र ग्रन्थकारैः उक्तानि। श्रवणं, मननं, निदिध्यासनं, समाधिश्च इति। तत्र श्रवणं नाम किम् इति गतदिने अस्माभिः दृष्टं। द्वितीयं साधनं भवति मननम् इति। मननस्य लक्षणमुच्यते ग्रन्थकारैः। मननं तु श्रुतस्य अद्वितीयवस्तुनः वेदान्तानुगुणयुक्तिभिः अनवरतम् अनुचिन्तनम्। अनवरतम् अनुचिन्तनमेव मननम् इत्युच्यते। पूर्वं श्रवणमुक्तं। सर्वेषां वेदान्तवाक्यानाम् अद्वितीये ब्रह्मणि तात्पर्यनिश्चयः श्रवणम् इति उक्तं। श्रुतस्य अर्थस्य यः अर्थः श्रुतः, अद्वितीयं ब्रह्म श्रुतं, तस्य अद्वितीय ब्रह्मणः
वेदान्तानुगुणयुक्तिभिः युक्तयः नाम तर्काः वेदान्तविरुद्धः तर्कः अत्र विवक्षितः नास्ति वेदान्तानुगुणयुक्तिभिः वेदान्तानुगुणतर्कैः अनवरतं सर्वदा अनुचिन्तनं मननम् इत्युच्यते। यः कोऽपि विषयः भवतु विषयः अस्माभिः सम्यक् ज्ञातः चेदपि तस्मिन् विषये पुनः चिन्तनं कर्तव्यं। तेन सः विषयः इतोपि दृढः भवति, तस्य विस्मरणं न भवति, पुनः संशयादिकं न भवति। अतः सर्वत्र यः कोऽपि विषयः भवतु आदौ श्रवणं भवति, अनन्तरं तस्य मननं कर्तव्यम्। एवमत्रापि अद्वितीयवस्तुनः मनसि अनवरतं चिन्तनं कर्तव्यम् इति एतत्तु मननं। तृतीयं साधनं भवति निदिध्यासनमिति। निदिध्यासनमिति शब्दस्य ध्यानम् इत्यर्थः अथवा उपासना इत्यपि उच्यते। निदिध्यासनस्य लक्षणम् इत्थमस्ति: विजातीयदेहादिप्रत्ययरहित अद्वितीयवस्तु सजातीयप्रत्ययप्रवाहः निदिध्यासनम्। यदा अस्माभिः ध्यानं क्रियते तदानीं प्रत्ययानां प्रवाहः भवति। प्रत्ययशब्दस्य ज्ञानम् इत्यर्थः। बहूनि ज्ञानानि भवन्ति, ज्ञानानां प्रवाहः भवति। इदानीं विष्णोः यदि ध्यानं क्रियते तर्हि विष्णुः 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 इति विष्णुविषयकज्ञानानां प्रवाहः भवति। शिवस्य यदि ध्यानं क्रियते शिवः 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 इति समान अत्र लक्षणमेवम् उक्तं। विजातीयदेहादिप्रत्ययरहित अद्वितीयवस्तु सजातीयप्रत्ययप्रवाहः भवेत्। अत्र तु विषयः भवति अद्वितीयं ब्रह्म। अतः ब्रह्मविषयकज्ञानानि एव भवेयुः, तदानीमेव सजातीयप्रत्यय इत्युच्यते। सजाति इत्युक्ते मध्ये यदि ब्रह्मभिन्नं किमपि ब्रह्मभिन्नविषयकं यदि ज्ञानं भवति तर्हि तत् विजातीयप्रत्यय इत्युच्यते। यदि बाह्यविषयाणां मध्ये यदि चिन्तनं क्रियते, ब्रह्म विहाय अन्यस्य यस्य कस्यापि विषयस्य यदि चिन्तनं क्रियते, सः विषयः विजातीयः, ब्रह्म भिन्नः विषयः इति। अतः समान सजातीयप्रत्ययप्रवाहः भवेत्। यदि ब्रह्मणः चिन्तनं क्रियते तर्हि केवलं ब्रह्मणः एव ज्ञानानि भवेयुः। एतत् निदिध्यासनम् इत्युच्यते। एवं विजातीयदेहादिप्रत्ययरहित सजातीय अद्वितीयवस्तु सजातीयप्रत्ययप्रवाहः। पुनः चतुर्थं साधनं भवति समाधिः इति। समाधिः द्विविधः, सविकल्पको निर्विकल्पकश्चेति। समाधिः अत्र द्विविधः भवति, सविकल्पकसमाधिः पुनः निर्विकल्पकसमाधिः इति। आदौ सविकल्पको नाम ज्ञातृज्ञानादिविकल्पलय अनपेक्षया अद्वितीयवस्तुनि तदाकाराकारितायाः चित्तवृत्तेः अवस्थानं। चित्तवृत्तेः अथवा मनसः अवस्थानम् अद्वितीये ब्रह्मणि। किन्तु अत्र कश्चन विशेषः वर्तते। ज्ञातृज्ञानादिविकल्प अनपेक्षया इत्युक्तं। सविकल्पकः इति कथनेनैव ज्ञायते अत्र विकल्पाः भवन्ति, अर्थात् भेदबुद्धिः अत्र भवति। मया पूर्वमपि कदाचित् उक्तमासीत्, त्रिपुटी इत्युच्यते। ज्ञाता, ज्ञानं, ज्ञेयम् इति। उपासकः, उपासना, उपास्यम् इत्यपि वक्तुं शक्यते। प्रमाता, प्रमाणं, प्रमेयम् इत्यपि वक्तुं शक्यते। यदा निर्विकल्पकसमाधिः भवति तदानीं भेदबुद्धिः भवति। अहं ज्ञाता अथवा अहम् उपासकः, इयम् उपासनारूपा क्रिया, ब्रह्म उपास्यम् इति भेदबुद्धिः भवति। किन्तु तत्र विषयः यः भवति तत्तु अद्वितीयं ब्रह्म, यत् द्वैतरहितं ब्रह्म, अखण्डं ब्रह्म, तदेव अत्र विषयः। किन्तु भेदबुद्धिरपि भवति इति विशेषः। ज्ञातृज्ञानादिविकल्प एतेव विकल्पाः। ज्ञाता, ज्ञानं, ज्ञेयम् इति अत्र विकल्पः अस्ति इति कारणात् सविकल्पकः इत्युच्यते। विकल्पानां लयः अत्र न भवति। पुनः विषयः भवति अद्वितीयवस्तु। तस्मिन् अद्वितीयवस्तुनि तदाकाराकारितचित्तवृत्तेः, चित्तवृत्तिः अन्तःकरणस्य परिणामः भवति। अत्र विषयः ब्रह्म इति कारणात् ब्रह्माकारेण अन्तःकरणस्य परिणामः भवति। अतः तदाकाराकारितायाः चित्तवृत्तेः अवस्थानम् अद्वितीये ब्रह्मणेव मनसः समाधानम्
समाधिः, किन्तु अत्र भेदबुद्धिः अपि भवति, विकल्पाः भवन्ति। तत्र कश्चन दृष्टान्तः दीयते, तदा मृन्मय गजादिभानेऽपि मृद्भानवत् द्वैतभानेऽपि अद्वैतं वस्तु भासते। अत्र विषयः अद्वैतं वस्तु, द्वैतरहितं वस्तु, किन्तु भेदः अपि तदानीम् अनुभूयते। तर्हि एतत् कथं परस्परविरुद्धं खलु इति चेत् तत्र कश्चन दृष्टान्तः दीयते, मृन्मय गजादिभानेऽपि। इदानीं कश्चन मृन्मयः गजः अस्ति, बालानां कृते क्रीडार्थं मृन्मयः गजः भवति। मृन्मयं गजं दृष्ट्वा अस्माभिः अयं गजः इति उच्यते, किन्तु अयं गजः मृदेव इत्यपि अस्माकं ज्ञानं भवति। यथा कश्चन चेतनः गजः भवति चेत् चेतनगजेन सह यथा व्यवहारः क्रियते, तद्वत् मृन्मयगजेन सह अस्माभिः व्यवहारः न क्रियते। यद्यपि अयं गजः इत्युच्यते, किन्तु अयं गजः मृत्तिका एव इत्यपि अस्माकं ज्ञानं भवति। तद्वदत्रापि द्वैतभानेऽपि विकल्पानां भानं तु अत्र भवति। सविकल्पक समाधौ अहं ज्ञाता अन्यः ज्ञेयं ब्रह्म अन्यत्, तथापि अत्र अद्वैतं वस्तु भासते। यत् उपास्यं ब्रह्म अस्ति तत्तु भेदरहितं। वस्तुतः ब्रह्मणः भेदः नास्ति, अर्थात् अहमेव ब्रह्म इति जीवब्रह्मणोः अभेदः। अत्र अखण्डं ब्रह्म एव अत्र विषयः इति तु तदानीं भासते। एवम् अयं सविकल्पकसमाधिः। तर्हि द्वितीयः भवति निर्विकल्पकसमाधिः। निर्विकल्पकस्तु ज्ञातृज्ञानादि विकल्पलयापेक्षया अद्वितीयवस्तुनि तदाकाराकारितायाः चित्तवृत्तेः अतितरमेकीभावेन अवस्थानम्। अत्र निर्विकल्पकसमाधि इति नाम्ना एव ज्ञायते। अत्र विकल्पाः न भासन्ते, विकल्पानां भानं न भवति। ज्ञातापि ज्ञेये ब्रह्मणि एव लीनः भवति। ज्ञानरूप क्रिया अपि, उपासनारूप क्रिया अपि तदानीं न भासते इति भेदः। विकल्पलयापेक्षया विकल्पानाम् अत्र लयः भवति। पुनः अद्वितीयवस्तुनि तदाकाराकारितायाः चित्तवृत्तेः अत्यन्तम् अतितरम् एकीभावेन, अत्यन्तम् अत्र एकत्वं भवति। अत्यन्तम् अत्र ब्रह्मणि अभेदः भवति। अतः यथा सुषुप्तौ जीवः ब्रह्मैव भवति, स्वस्वरूपम् आनन्दम् अनुभवति, तद्वत् निर्विकल्पकसमाधौ अपि सः भेदं न अनुभवति। ब्रह्मणि एव उपासकः अथवा कश्चित् योगी लीनः भवति इति सविकल्पक निर्विकल्पक भेदद्वयम् इति समाधेः भेदद्वयम् उक्तं। तत्र तयोः भेदः अपि उक्तः। तदा तु जलाकाराकारित लवण अनवभासेन जलमात्र अवभासवत् अद्वितीयवस्त्वाकाराकारित चित्तवृत्त्यनवभासेन अद्वितीयवस्तुमात्रम् अवभासते। दृष्टान्तः अपि अत्र कश्चन दीयते। लवणपिण्डः यदा भवति तदानीं तु दृश्यते, किन्तु तदेव यदा लीनं भवति, लवणं यदा जले लीनं भवति तदानीं जलं मात्रं दृश्यते, लवणस्य दर्शनं तु न भवति। यद्यपि तत्र लवणं जले भवति, तथापि लीनम् इति कारणात् तस्य दर्शनं न भवति। तद्वदत्रापि चित्तवृत्तिः अस्ति, किन्तु चित्तवृत्तिः इदानीं ब्रह्मणि लीना इति कारणात् कोऽपि विकल्पः अस्याम् अवस्थायां नानुभूयते इति विशेषः। ततश्च अस्य सुषुप्तेश्च अभेदशङ्का न भवति। इदानीम् अत्र तर्हि अयमेव कदाचित् प्रश्नः स्यात्, तर्हि सुषुप्त्यवस्थायामपि भेदः न अनुभूयते, जीवः ब्रह्मणि लीनः भवति, तर्हि निर्विकल्पकसमाधौ अपि तथैव भवति खलु, तर्हि कः भेदः इति चेत् उभयत्र वृत्त्यभाने समानेऽपि तत् सद्भाव असद्भावमात्रेण अनयोः भेदोपपत्तेः। अनयोः कः भेदः इति चेत् सुषुप्तौ वृत्तेः अन्तःकरणवृत्तेः भानं न भवति, समाधौ अपि अन्तःकरणवृत्तेः भानं न भवति। भेदः कः इति चेत् वस्तुतः सुषुप्तौ अन्तःकरणवृत्तिरेव न भवति इति भेदः। समाधौ निर्विकल्पकसमाधौ अन्तःकरणवृत्तिः भवति चेदपि तस्याः भानं न भवति। सुषुप्तौ तु अन्तःकरणवृत्तिः न भवति इति पूर्वमपि उक्तं। तदानीम् अविद्यावृत्तयः भवन्ति, तेन
ईश्वरप्राज्ञयोः आनन्दानुभवः भवति इति पूर्वमपि उक्तमासीत्। अन्तःकरणवृत्तयः तदानीं न भवन्ति। अतः तत् सद्भाव असद्भावमात्रेण, तत् नाम अन्तःकरणवृत्तेः सद्भावः भवति निर्विकल्पकसमाधौ, असद्भावः भवति सद्भावः न भवति सुषुप्तौ इति भेदः। एवं तत्र निर्विकल्पकसमाधिः उक्तः। अग्रे ग्रन्थकारैः उच्यते अस्य अङ्गानि, अस्य इत्युक्ते पुनः निर्विकल्पकसमाधेः अङ्गानि अपि उच्यन्ते। सविकल्पकसमाधेः अङ्गानि इति नार्थः, सविकल्पकसमाधिः अपि निर्विकल्पकसमाधेः अङ्गं भवति। एवमेव अन्यानि अपि अत्र अङ्गानि सन्ति। एतत् सर्वं योगदर्शनेपि उच्यते। योगसूत्रेषु अपि एतत् भवन्तः द्रष्टुं शक्नुवन्ति। तदेव अत्रापि स्वीकृतमस्ति। अत्र तथा कोऽपि भेदः नास्ति। योगदर्शने यानि अङ्गानि उच्यन्ते तानि एव अत्रापि उक्तानि। यम नियम आसन प्राणायाम प्रत्याहार धारण ध्यान समाधयः इति 8 अङ्गानि। अत्र यमाः के इति चेत् तत्र अहिंसा सत्य अस्तेय ब्रह्मचर्य परिग्रहाः यमाः। एतेषां लक्षणं प्रायः सर्वे भवन्तः जानन्ति। योगदर्शने यत् लक्षणम् उच्यते एतेषां तदेव लक्षणम् अत्रापि समानं, तथा कोऽपि भेदः नास्ति। अतः अहिंसा सत्य अस्तेय ब्रह्मचर्य अपरिग्रहाः यमाः भवन्ति। पुनः नियमाः शौच सन्तोष तपस्वाध्याय ईश्वरप्रणिधानानि तत्र नियमाः भवन्ति। एतदपि योगदर्शने यथा उच्यते तथैव अत्रापि स्वीकृतं। पुनः आसनानि करचरणादि संस्थान विशेषलक्षणानि पद्म स्वस्तिकादीनि आसनानि। रेचकपूरक कुम्भलक्षणाः प्राणनिग्रहोपायाः प्राणायामाः, प्राणस्य निग्रहः प्राणायामः इत्युच्यते। इन्द्रियाणां स्वस्वविषयेभ्यः प्रत्याहरणं प्रत्याहारः, इन्द्रियाणां निग्रहः प्रत्याहारः इत्युच्यते। अद्वितीयवस्तुनि अन्तरिन्द्रियधारणं धारणा, अन्तरिन्द्रियस्य मनसः समाधानम् अत्र धारणा इत्युच्यते। पुनः तत्र अद्वितीयवस्तुनि विच्छिद्य अन्तरिन्द्रियवृत्तिप्रवाहः ध्यानं प्रायः निधिध्यासनम् इति उभयमपि समानमेव भवति। पुनः अन्तिमम् अत्र अङ्गं भवति समाधिः इति अस्ति। समाधिः नाम अत्र सविकल्पकसमाधिः। समाधिस्तु उक्तः सविकल्पक एव। एवं सविकल्पकसमाधिः अपि निर्विकल्पकसमाधेः एकम् अङ्गम्। एवमेव अन्यानि अपि अङ्गानि अत्र उक्तानि। एतेषां सर्वेषामपि अनुष्ठानं कर्तव्यम् इत्यर्थः। एवम् अत्र 4 अपि साधनानि उक्तानि। अस्य उपसंहारः क्रियते। एवम् अस्य अङ्गिनः, इदानीम् अङ्गी भवति निर्विकल्पकसमाधिः, तस्य अङ्गानि अन्यानि कथितानि। अस्य अङ्गिनः निर्विकल्पकस्य लय विक्षेप कषाय रसास्वाद लक्षणाः 4 विघ्नाः सम्भवन्ति। यदा निर्विकल्पकसमाधेः अनुष्ठानम् अस्माभिः क्रियते अथवा यत्नः क्रियते तदानीं विघ्नाः भवितुमर्हन्ति। तेषामपि निवारणं कर्तव्यम्। प्रायः 4 विघ्नाः भवन्ति। तेषामपि नामानि उक्तानि। लयः इति कश्चन विघ्नः, विक्षेपः, कषायः, रसास्वादः लक्षणाः 4 एते विघ्नाः सम्भवन्ति। प्रायः योगदर्शनेपि उच्यते। तर्हि लयः कः इति चेत् ग्रन्थकारैः लक्षणमुच्यते। लयस्तावत् अखण्डवस्तु अनवलम्बनेन चित्तवृत्तेः निद्रा। वस्तुतः चित्तवृत्तेः अवलम्बनं भवेत्, ब्रह्मणि एव चित्तवृत्तिः भवेत्, मनसः समाधानं भवेत् अद्वितीयवस्तुनि ब्रह्मणि। किन्तु यदि निद्रा भवति तदानीम् अयं कश्चन विघ्नः इत्युच्यते। अतः लयः इति कश्चन दोषः अथवा विघ्नः। निद्रा एव अत्र चित्तवृत्तेः निद्रा एव लयः इत्यनेन उच्यते। लयः इति शब्दस्य अन्येपि अर्थाः सन्ति। अत्र तु लयः इति शब्दस्य चित्तवृत्तेः निद्रा इत्यर्थः। पुनः द्वितीयः अत्र विघ्नः विक्षेपः इति। अखण्डवस्तु अनवलम्बनेन चित्तवृत्तेः अन्यावलम्बनम्। यदि ब्रह्मविषयकं चिन्तनं
भवेत्, तो ब्रह्मणः ध्यानं भवेत्, किन्तु ब्रह्म विहाय विषयान्तरे यदि मनः प्रवृत्तं भवति, बाह्यविषयेषु यदि मनसः प्रवृत्तिः भवति, तर्हि सोऽपि कश्चन विघ्नः भवति, विक्षेप इति शब्देन उच्यते। अनन्तरं तृतीयः अत्र उच्यते रसास्वाद इति, तस्य अर्थः कषायः इति अस्ति, तस्य अर्थः उच्यते लयविक्षेप अभावेपि चित्तवृत्तेः रागादिवासनया स्तब्धीभावात् अखण्डवस्तु अनवलम्बनं कषायः। कदाचित् चित्तवृत्तेः स्तब्धीभावः भवति, तदानीं लयः, निद्रापि न भवति, कदाचित् अन्येषां विषयाणां चिन्तनमपि न भवति, विक्षेपः अपि न भवति, तथापि रागादिवासनया पूर्वं रागादिकं पूर्वं समाधेः पूर्वं यत्किमपि अनुभूतं तत् संस्कारवशात् इदानीं मनसः स्तब्धीभावः भवति चेत् कषायः इत्युच्यते। पुनः रसास्वादः इति अन्तिमः उच्यते, अखण्डवस्तु अनवलम्बनेनापि चित्तवृत्तेः सविकल्पक आनन्द आस्वादनं रसास्वादः। पूर्वं निर्विकल्पकसमाधेः पूर्वं सविकल्पकसमाधिः भवति, ततः क्रमशः निर्विकल्पकसमाधिः भवेत्, किन्तु यदि कश्चित् सविकल्पकसमाधौ एव भवति चेत् तत्रैव यदि रसास्वादं करोति, ब्रह्मणः एव चिन्तनं यद्यपि करोति, किन्तु तदानीं भेदबुद्धिः भवति, विकल्पाः भवन्ति, ततः क्रमशः सः इतोपि निर्विकल्पकसमाधिं प्रति गच्छेत्, किन्तु यदि तदेव तत्रैव तिष्ठति चेत् तदानीं रसास्वादः इति अयमपि कश्चन विघ्नः भवति। अतः समाध्यारम्भसमये सविकल्पकानन्द आस्वादनं अत्र रसास्वादः इति एवं विघ्नचतुष्टयम् अत्र भवति, एतेषामपि निवारणं कर्तव्यम्। अनेन विघ्नचतुष्टयेन विरहितं चित्तं तु विघ्नचतुष्टयेन विरहितं भवेत्, तदानीमेव निर्विकल्पकसमाधिः सिद्ध्यति। अतः निर्वातदीपवत् अचलं सत् सदखण्डचैतन्यमात्रम् अवतिष्ठते यदा तदा निर्विकल्पकसमाधिः इत्युच्यते। अतः विघ्नरहितं भवेत् चित्तं, पुनः निर्वातदीपवत् इति अत्र दृष्टान्तः दीयते। गीतायाम् अयं दृष्टान्तः उक्तः, यथा वायुरहिते देशे यदि दीपः भवति तदानीं दीपस्य इतस्ततः चलनं न भवति। अतः तद्वत् मनसः अपि अत्र निग्रहः भवेत्, मनसः एकाग्रता भवेत्। निर्वातदीपवत् अचलं सदखण्डचैतन्यमात्रं यदा चित्तं ब्रह्मणि एव अवस्थितं भवति, ब्रह्मणः विषये एव मनसः समाधिः भवति, समाधानं भवति, तदानीं निर्विकल्पकः समाधिः इत्युच्यते। अत्र कश्चन श्लोकः अपि उदाहृतः, लये सम्बोधये चित्तं विक्षिप्तं शमयेत् पुनः सकषायं विजानीयात् शमप्राप्तं न चालयेत्, नास्वादयेत् रसं तत्र निस्सङ्गप्रज्ञया भवेत्। लये, लयः भवति, यदि निद्रा भवति तर्हि सम्बोधयेत् चित्तं, तस्य जागरणं भवेत् चित्तस्य। विक्षिप्तं शमयेत् पुनः, बाह्यविषयाणां यदि चिन्तनं भवति तर्हि शमः, बाह्येन्द्रियनिग्रहः, अन्तरिन्द्रियनिग्रहः कर्तव्यः। पुनः सकषायं विजानीयात्, मनसः स्तब्धीभावः अपि न भवेत्, क्षमप्राप्तं न चालयेत्, पुनः तस्य चाञ्चल्यमपि न भवेत्, एकाग्रता मनसः भवेत्। न आस्वादयेत् रसं, रसास्वादः अपि न भवेत्, निस्सङ्गः प्रज्ञया भवेत्। तत्र एवं विवेकबुद्धिः भवेत् समाधेः अनुष्ठानसमये, तदानीमेव निर्विकल्पक समाधिः इत्युच्यते। यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता इति गीतायाः वाक्यमपि अत्र उदाहृतम्। एवम् अत्र मोक्षसाधनानि इति विचारः समाप्तः। ततः परम् अन्तिमः कश्चन विषयः वर्तते, जीवन्मुक्तलक्षणम् इति ग्रन्थकारैः उच्यते, अथ जीवन्मुक्तलक्षणम् उच्यते। इदानीं मुक्तिः इति शब्दस्य मोक्षः इत्यर्थः। मुक्तिः द्विविधा भवति, जीवन्मुक्तिः तथा विदेहमुक्तिः इति। तत्र यदि कश्चित् जीवति, जीवन्मुक्तिः इति शब्देनैव ज्ञायते, सः जीवति तथापि सः मुक्तः। मुक्तः नाम सः ब्रह्मज्ञानं प्राप्तवान्,
किन्तु ब्रह्मज्ञानप्राप्त्यनन्तरमपि सः जीवति। तर्हि एतत् कथं परस्परविरुद्धं खलु इति चेत् अत्र कारणमस्ति कर्मत्रयं भवति। सञ्चितकर्म, प्रारब्धकर्म, आगामिकर्म इति कर्मत्रयम् उच्यते। तत्र सञ्चितकर्म इत्युक्ते सञ्चितं नाम पूर्वं कृतं सर्वमपि, पूर्वं यत्किमपि कर्म कृतं तत्सर्वमपि सञ्चितकर्म इत्युच्यते। अस्मिन् जन्मनि कृतं स्यात्, गतजन्मनि कृतं स्यात्, प्रगतजन्मनि कृतं स्यात्, यत्किमपि एतावत्पर्यन्तं यस्य कर्मणः भोगः न जातः, यस्य कर्मणः फलं न प्राप्तं, तादृशं सर्वमपि कर्म सञ्चितकर्म इत्युच्यते। तानि इतः परं सञ्चितकर्मण एव इतः परम् अस्माकं जन्मप्राप्तिः भवति फलरूपेण। तानि सञ्चितकर्माणि इत्युच्यन्ते। पुनः प्रारब्धकर्म इति वर्तते, यस्य कर्मणः फलम् इदानीम् आरब्धं तादृशं कर्म प्रारब्धकर्म इत्युच्यते। इदानीम् अस्माकं यत् जन्म अस्ति एतत्तु प्रारब्धकर्मणः फलं, तत् फलं तु आरब्धं, तस्यैव इदानीं भोगः प्रचलति, सुखं वा दुःखं वा इदानीम् अनुभूयते। अतः तादृशं कर्म प्रारब्धकर्म इत्युच्यते। पुनः आगामिकर्म इत्युक्ते अग्रे करिष्यमाणं कर्म आगामिकर्म इत्युच्यते। इदानीं किं भवति, प्रारब्धकर्मणा अस्माकम् इदानीं किमपि जन्म प्राप्तं, पुनः बहूनि सञ्चितकर्माणि सन्ति, अतः अन्यत् किमपि कर्म पुनः फलं यदा ददाति तदानीं जन्मान्तरं भवति। यत् यस्य कर्मणः फलम् इदानीम् आरब्धं तेन इदानीं मनुष्यजन्म वा पशुजन्म वा किमपि जन्म भवति, तत्र कर्मानुसारेण सुखं दुःखं किमपि अनुभूयते। इदं कर्म यदा समाप्यते तदानीम् इतोपि सञ्चितकर्माणि सन्ति बहूनि, अतः अन्यस्य कस्यचित् कर्मणः फलं तदपि पुनः जन्म भवति इति कारणात् पुनः जन्मान्तरं भवति, अथवा सः लोकान्तरं गच्छति, तत्र मनुष्यजन्म वा अथवा देवजन्म वा किमपि भवति, सः अथवा अत्रैव पुनः मनुष्यजन्म अपि स्यात्। एवं सञ्चितकर्माणि सन्ति, तेन तस्य जन्मप्राप्तिर्भवति। किन्तु इदानीमेव अस्मिन् जन्मनि एव यदि कस्यचित् ब्रह्मज्ञानं भवति, तदानीं किं भवति, ब्रह्मज्ञानेन सञ्चितकर्मणां नाशः भवति। सहस्रशः यदि सञ्चितकर्माणि सन्ति चेदपि सर्वेषां कर्मणां सञ्चितकर्मणां नाशः ब्रह्मज्ञानेन युगपत् सर्वेषामपि नाशः भवति। अतः इतः परं तस्य जन्म न भवति। नाम आगामिकर्म इतः परं तु सः कर्म न करोति। नाम कर्म अस्माभिः कदा क्रियते, यदि कर्तृत्वबुद्धिरस्ति अथवा भोक्तृत्वबुद्धिरस्ति तदानीमेव अविद्यादशायामेव अस्माभिः कर्म क्रियते। स्वर्गकामो यजेत इत्युच्यते। स्वर्गे यस्य इच्छा अस्ति सेव यागं करोति, इच्छा अस्ति इति कारणादेव सः करोति। यदि करोति तर्हि अवश्यं तस्य फलप्राप्तिरपि भवति, अतः सः जन्म प्राप्नोति। किन्तु यः ब्रह्मज्ञानं प्राप्तवान् सः मुक्तः, सः ब्रह्मणः स्वरूपम् आनन्दम् अनुभवति। अतः तस्य अन्येषु विषयेषु ततः परम् इच्छा न भवति, स्वर्गादिषु तस्य इच्छा एव न भवति, कर्तृत्वबुद्धिरेव न भवति, अहं कर्ता अहं भोक्ता इत्यादि बुद्धिरेव न भवति, अतः सः कर्म न करोति। अतः इतः परम् आगामिकर्म इति किमपि न भवति। सञ्चितकर्माणि सर्वाणि अपि नष्टानि ब्रह्मज्ञानेन, अतः सञ्चितकर्मणापि इतः परं जन्म न भवति। तर्हि यत् प्रारब्धकर्म अस्ति, येन कर्मणा इदानीम् इदं यत् प्रकृतम् इदानीं जन्म यदस्ति तत्तु तस्य तु प्रारब्धकर्मणः नाशः मध्ये न भवति। तस्य मध्ये कदाचित् ब्रह्मज्ञानं जातं चेदपि प्रारब्धकर्मणः ब्रह्मज्ञानेन नाशः नास्ति, तस्य भोगेनैव क्षयः। उपनिषत्सु अन्येषु ग्रन्थेषु अपि उच्यते, प्रारब्धकर्मणः भोगेनैव क्षयः भवति, नाशः भवति। अतः इतोपि तस्य आयुः अस्ति, इतोपि कर्मणः फलम् अवशिष्टमस्ति, तर्हि अवश्यं सः जीवति यद्यपि ब्रह्मज्ञानं जातं। किन्तु सः पूर्वं यथा भवति तथा ब्रह्मज्ञानानन्तरं न भवति। सः तु जानाति परमार्थतः प्रपञ्चः नास्ति, तस्य कर्तृत्व भोक्तृत्वादिबुद्धिः अपि न भवति। अस्माकं दृष्ट्या सः पूर्वं यथा आसीत् तथैव सः सुखं दुःखम् इत्यादिकमपि अनुभवति इति अस्माकं दृष्ट्या सः जीवति, किन्तु सः स्वयं जानाति तस्यापि शरीरं तु भवति, शरीरं विना भोगः न भवति, प्रारब्धकर्मणः भोगः शरीरे एव भवेत्।
अतः तस्य शरीरस्य नाशः एतावता न जातः, प्रारब्धकर्म इतोपि अवशिष्टम् इति कारणात् अतः सः मोक्षानन्तरमपि जीवति, अतः जीवन्नेव सः मुक्तः, अतः जीवन्मुक्तः इत्युच्यते। तत्र प्रारब्धकर्मणः विषये ग्रन्थेषु अथवा उपनिषत्सु दृष्टान्तः दीयते मुक्त इषुवत् इति। इषुवत् इत्युक्ते यथा अस्माभिः एकवारं बाणस्य प्रयोगः कृतः चेत् तर्हि तद् अवश्यं लक्ष्यं प्रति गच्छति। मध्ये एकवारं प्रयोगः जातः चेत् मध्ये तस्य स्थगनं कर्तुं न शक्यते, तदवश्यं लक्ष्यं प्रति गच्छति। तद्वत् प्रारब्धकर्मणः फलं यदि आरब्धं तर्हि अवश्यं तस्य समाप्तिः भवेत्। तस्य समाप्तिपर्यन्तमपि मध्ये प्रारब्धकर्मणः नाशः न भवति, केनापि न भवति, ब्रह्मज्ञानेनापि न भवति। अतः एतादृशः कश्चित् जीवन्मुक्तः इत्युच्यते। पुनः विदेहमुक्तिः इत्यस्ति। विदेहमुक्तिः इति तदपि नाम्ना एव ज्ञायते। तदानीं देहः न भवति। यदा देहस्य नाशः भवति, देहस्य नाशः कदा भवति? प्रारब्धकर्म समाप्तं चेत् इतः परं भोगः नास्ति, भोगायतनं शरीरं। यदि भोगः नास्ति तर्हि भोगस्य आश्रयभूतं शरीरमपि नापेक्षितम्, अतः सः लोकदृष्ट्या मृतः इत्युच्यते। तस्य स्थूलशरीरस्य नाशः भवति, तदानीं विदेहमुक्तिः इत्युच्यते। अतः पूर्वं सः जीवन्मुक्तः। यदा प्रारब्धकर्मणः फलमपि समाप्तं, भोगः समाप्तः, तर्हि ततः परं सः तस्य शरीरमपि न भवति, शरीरं नष्टम् इति कारणात् विदेहमुक्तिः इति ततः परम् उच्यते। एवम् अत्र तर्हि जीवन्मुक्तः कथं भवति, तस्य किं लक्षणं? विदेहमुक्तिः यदा भवति तदानीं सः ब्रह्मणि एव लीनः भवति, ब्रह्मणः यत् स्वरूपं तदेव तस्यापि स्वरूपं भवति। किन्तु जीवन्मुक्तस्य लक्षणं किं, सः कथं भवति इत्यादि विषये किञ्चिदत्र ग्रन्थकारैः अन्ते उच्यते। अथ जीवन्मुक्तलक्षणम् उच्यते। जीवन्मुक्तो नाम, आदौ जीवन्मुक्तः कः इत्युच्यते, स्वस्वरूप अखण्ड ब्रह्मज्ञानेन तदज्ञान बाधनद्वारा स्वस्वरूप अखण्ड ब्रह्मणि साक्षात्कृते अज्ञान तत्कार्य संचितकर्म संशय विपर्ययादीनामपि बाधितत्वात् अखिल बन्धरहितो ब्रह्मनिष्ठः। ब्रह्मनिष्ठः, ब्रह्म तत्परः, यः ब्रह्मणि एव सर्वदा भवति, सः ब्रह्मनिष्ठः, सः जीवन्मुक्तः इत्युच्यते। किन्तु तस्य अन्यानि अपि अत्र विशेषणानि उक्तानि। स्वस्वरूप अखण्ड ब्रह्मज्ञानेन, ब्रह्मज्ञानं तु जातं, श्रवणं मननं निधिध्यासनम् इत्यादिकं कृतमिति कारणात् अहं ब्रह्मास्मि इति ब्रह्मसाक्षात्कारः तस्य जातः। तेन ज्ञानेन किं भवति, तदज्ञानं, ब्रह्मविषयकं यदज्ञानं तस्य आदौ बाधः भवति। कारणं न भवति चेत् कार्यमपि न भवति। अज्ञानस्य नाशे सति तत्कार्यस्य प्रपञ्चस्यापि नाशः भवति। तेन स्वस्वरूप अखण्ड ब्रह्मणि साक्षात्कृते अज्ञान तत्कार्य, सर्वमपि जगत् तत्कार्यं। पुनः सञ्चितकर्म, सञ्चितकर्मणामपि विषये मया उक्तं, सञ्चितकर्मणां सर्वेषामपि युगपत् नाशः भवति। संशयविपर्ययादीनामपि तदानीं ततः परं संशयः न भवति, मिथ्याज्ञानादिकमपि न भवति। बाधितत्वात्, एतत् सर्वमपि बाधितं भवति इति कारणात् अखिल बन्धरहितः, ततः परं कोऽपि बन्धः तस्य नास्ति। अस्माकं दृष्ट्या सः जीवति, किन्तु सः तु जानाति परमार्थतः किमपि ब्रह्ममात्रं, ब्रह्मसत्यं जगन्मिथ्या इति सः जानाति, बन्धरहितः ब्रह्मनिष्ठः। एतादृशः कश्चित् जीवन्मुक्तः। एतादृशाः बहवः भवितुमर्हन्ति, अस्माभिः न ज्ञायते। वयं कदाचित् एते उन्मत्ताः इत्यादिरूपेण चिन्तयामः, किन्तु कदाचित् ते ब्रह्मज्ञानिनः अपि भवितुमर्हन्ति। विद्यते हृदये ग्रन्थिश्चिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे इति श्रुतिः अपि अत्र प्रमाणं। यदि यदा ब्रह्मज्ञानं भवति तदानीम् अस्य कर्माणि क्षीयन्ते, छिद्यन्ते सर्वसंशयाः, विद्यन्ते हृदये ग्रन्थि इत्यादिरूपेण एतत् श्रुतिवाक्यं प्रसिद्धमस्ति। कर्माणि क्षीयन्ते इत्यनेन सर्वाणि सञ्चितकर्माणि क्षीयन्ते इत्यर्थः। प्रारब्धकर्मणः क्षयः न भवति। अयं तु व्युत्थानसमये। इदानीं पुनः तस्य विषये उच्यते। व्युत्थानसमये इत्युक्ते समाधेः अनन्तरं, निर्विकल्पकसमाधेः। अयमपि श्रवणमननादीनाम् अनुष्ठानं कृत्वा
सविकल्पकसमाधि निर्विकल्पकसमाधि इत्यादि साधनानि उक्तानि तेषाम् अनुष्ठानेनैव अयं जीवन्मुक्तः मोक्षं प्राप्तवान्। व्युत्थानसमये यदा ततः उत्थानं भवति तदानीं मांसशोणितमूत्रपुरीषादिभाजनेन शरीरेण पुनः आन्द्यमान्द्य अपटत्वादिभाजनेन इन्द्रियग्रामेण इदानीं शरीर इन्द्रियादीनां किञ्चित् वर्णनं क्रियते। तेन वस्तुतः शरीरादिकं कथं भवति इति ग्रन्थकारैः वर्णनं क्रियते। तेन अस्माकं संसारात् विरक्तिः भवेत्। एतत् ज्ञात्वा एतत् पठित्वा संसारात् अस्माकं विरक्तिः भवेत्। तदर्थं शरीरादि विषये अत्र किञ्चित् उच्यते। शरीरं वस्तुतः कथं भवति? मांसशोणितमूत्रपुरीषादिभाजनेन। शरीरम् इत्युक्ते एतेषां सर्वेषाम् आश्रयं मांस रक्त मूत्र मलमूत्रादीनाम् आश्रयभूतेन शरीरेण अस्यापि जीवन्मुक्तस्यापि शरीरेण सह सम्बन्धः भवति। प्रारब्धकर्म अस्ति इति कारणात् तस्य इतोपि सुखदुःखयोः भोगः अस्ति। तत्तु शरीरेणैव भवति इति कारणात् एतादृशेन शरीरेण आन्द्यमान्द्य अपटत्वादिभाजनेन इन्द्रियग्रामेण इन्द्रियसमूह तत्र यदा कदाचित् युवावस्था भवति तदानीं तु शरीरं स्वस्थं भवति, रोगादिकं न भवति। पुनः इन्द्रियाणामपि सामर्थ्यं सम्यक् भवति। सम्यक् वयम् इन्द्रियैः द्रष्टुम् इत्यादिकं कर्तुं शक्नुमः। किन्तु यदा वयः क्रमशः वर्धमानं भवति तदानीम् इन्द्रियाणां सामर्थ्यं क्षीणं भवति। पुनः शरीरमपि तथैव जीर्णं भवति। रोगादीनां वशात् रोगादिकं भवति इति कारणात् शरीरमपि यथा पूर्वं भवति तद्वत् न भवति। अतः अत्र आन्द्य मान्द्य अपटत्वादि भाजनेन इन्द्रियग्रामेण इत्युक्तम्। इन्द्रियसमूहः तत्र इन्द्रियदोषाः क्रमशः तेषां सामर्थ्यमपि क्षीणं भवति। अतः एतादृश इन्द्रियाणि एव भवन्ति। पुनः अशनाय पिपासा शोकमोहादिभाजनेन अन्तःकरणेन अन्तःकरणस्य धर्मः सर्वदा बुभुक्षा भवति, पिपासा भवति, शोकमोहादिकं भवति। अवश्यं भवति। मनुष्यजन्म वा भवतु किमपि जन्म भवतु सर्वदा कदाचित् सुखं भवति चेदपि तत्तु क्षणिकं, दुःखमेव अधिकं भवति इत्यादिकम् अत्र दर्शितम्। एवं पूर्वपूर्ववासनया क्रियमाणानि कर्माणि भुज्यमानानि ज्ञान अविरुद्ध आरब्ध फलानि। सः कर्म करोति। पूर्वं यथा सः कर्म कुर्वन् आसीत् तथैव वासनाबलेन तत् संस्कारबलेन अयम् इतः परमपि जीवन्मुक्तः अपि कर्माणि करोति। किन्तु तस्य कर्तृत्वबुद्धिः न भवति। पुनः फलभोगः अपि भवति केवलं प्रारब्धकर्मणः। अतः ज्ञान अविरुद्ध आरब्धफलानि भुज्यमानानि च पुनः पश्यन्नपि बाधितत्वात् परमार्थतः न पश्यति। अतः पश्यन्नपि न पश्यति इत्युच्यते। वस्तुतः सः एतत् सर्वं करोति चेदपि सः परमार्थतः किमपि न पश्यति। परमार्थतः प्रपञ्चस्य मिथ्यात्वं सः जानाति इत्यस्मात् कारणात् एवं यः भवति सः जीवन्मुक्तः इति तस्य लक्षणं। यथा तत्र दृष्टान्तः दीयते। इन्द्रजालमिदमिति ज्ञानवान् तद् इन्द्रजालं पश्यन्नपि परमार्थम् इदमिति न पश्यति इति। इन्द्रजालं वयं पश्यामः, अस्माभिः ज्ञायते। अत्र सः किञ्चित् यत् दर्शयति, यत्किमपि दर्शयति तत् सत्यं नास्ति इति अस्माभिः ज्ञायते। तथापि तस्य आनन्दः अस्माभिः अनुभूयते। किन्तु तद् मिथ्या इति, तत् सत्यं नास्ति इति ज्ञानं तु अस्माकं भवति। एवं जीवन्मुक्तस्यापि तथैव सः सुखं दुःखं किमपि अनुभवति चेदपि परमार्थतः किमपि नास्ति, ब्रह्ममात्रं सत्यमिति सर्वदा विवेकबुद्धिः तस्य भवति। एवमत्र श्रुतिवाक्यमपि उच्यते। अचक्षुः सचक्षुः अचक्षुरिव सकर्णो अकर्ण इव इत्यादि श्रुतेः। तस्य चक्षुः भवति चेदपि सः किमपि न पश्यति, परमार्थतः किमपि न पश्यति, ब्रह्ममात्रं पश्यति। तस्य श्रोत्राणि इन्द्रियाणि सन्ति चेदपि सः न शृणोति इत्यादिरूपेण सकर्णो अकर्ण इव। अकर्णः कश्चित् यथा भवति तथैव अयमपि भवति इति तात्पर्यम्। अत्र किञ्चित्
वाक्यमपि उदाहृतं, श्लोकः अपि उदाहृतः। सुषुप्तवत् जागृति यो न पश्यति, द्वयं च पश्यन्नपि अद्वयत्वतः, तथा च कुर्वन्नपि निष्क्रियश्च यः स आत्मवित् अन्य इति यः न अन्य इति यः निश्चयः। अस्य ज्ञानात् पूर्वं विद्यमानानामेव आहार विहारादीनाम् अनुवृत्तिवत् शुभवासनानामेव अनुवृत्तिर्भवति। शुभाशुभयोः औदासीन्यं वा इति तस्य विषये पुनः उच्यते। ज्ञानात् पूर्वं, ब्रह्मज्ञानात् पूर्वं सः तस्य यथा आहारविहारादिकम् आसीत्, आचारविचारादिकम् आसीत्, तेषामेव इतः परमपि अनुवर्तनं भवति। इदानीं जनकमहाराजः जीवन्मुक्तः इत्युच्यते। पूर्वं सः राजा आसीत्, ततः परमपि मोक्षानन्तरमपि यथा इतोपि विदेहमुक्तिः न जाता, जीवन्मुक्तिस्तु जाता, तदानीमपि सः पूर्वं यथा राज्ञः व्यवहारः आसीत् तथैव तस्य व्यवहारादिकम् आहारव्यवहारादिकम् अनुवर्तते। एवम् अत्र जीवन्मुक्तस्य विषयेपि उच्यते, पूर्वं विद्यमानानामेव आहारविहारादीनाम् अनुवृत्तिः, तथैव शुभवासनानामेव अनुवृत्तिर्भवति। जीवन्मुक्तः कश्चित् यद्यपि सः कर्तृत्वबुद्ध्या किमपि कर्म न करोति चेदपि पूर्वं शुभकर्माणि कृतानि, कदाचित् अशुभकर्माणि अपि कृतानि स्युः, किन्तु शुभकर्मणामेव इदानीम् अनुवर्तनं भवति। जीवन्मुक्तेः अनन्तरं सः अशुभकर्माणि तु न करोति, कर्मणामेव प्रायः अनुवृत्तिः भवति। यद्यपि तद्दृष्ट्या उभयमपि समानं, शुभकर्म भवतु अशुभकर्म भवतु, किमपि सः कर्तृत्वबुद्ध्या भोक्तृत्वबुद्ध्या न करोति, किन्तु शुभकर्मणामेव प्रायः अनुवृत्तिर्भवति। अथवा शुभाशुभयोः औदासीन्यं वा, एतत्तु भवति औदासीन्यं। सः उदासीनः भवति, केवलं साक्षिरूपेण भवति। साक्षी इति शब्दः लोकेपि प्रसिद्धः। साक्षी इत्युक्ते उदासीनः, किन्तु सः केवलं पश्यति, तस्य कर्तृत्वं न भवति। एवम् अयमपि उदासीनः भवति। तदुक्तं बुद्धाद्वैतसतत्वस्य यथेष्टाचरणं यदि शुनां तत्त्वदृशां चैव को भेदो अशुचिभक्षणे। अतः शुभकर्मणामेव अनुवृत्तिः भवति इति पूर्वमुक्तं। यदि बुद्धाद्वैतसतत्वस्य, यस्य ब्रह्मज्ञानं जातं, तस्यापि यदि यथेष्टाचरणं भवति, तर्हि यथेष्टं सः यदि आचरति, शुभकर्म वा भवतु अशुभकर्म भवतु सर्वं करोति इति यदि स्वीक्रियते, तर्हि शुनां तत्त्वदृशां चैव को भेदः अशुचिभक्षणे। शुनकः अपि अशुचिभक्षणं करोति, तत्त्वज्ञानी अपि अशुचिभक्षणं करोति चेत् कोऽपि भेदः न स्यात्। अतः शुभकर्मणामेव अनुवृत्तिः भवति। ब्रह्मविद्वं तथा मुक्त्वा स आत्मज्ञो न चेतरः। पुनः इदमपि उच्यते, तस्य अहङ्कारोऽपि न भवति। अहं ब्रह्मज्ञानी इति यः वदति, अहङ्कारेण यः वदति, सः वस्तुतः ब्रह्मज्ञानी न भवति। अत्र ब्रह्मविद्वं तथा मुक्त्वा, ब्रह्मविद्वमपि मुक्त्वा अहम् अहङ्कारी, अहं ब्रह्मास्मि इति तस्य अभिमानोऽपि न भवति, तादृश एव आत्मज्ञः इत्युच्यते। न इतरः, यः स्वयम् अहं ब्रह्मज्ञानी इति वदति, सः वस्तुतः ब्रह्मज्ञानी न भवति इति तात्पर्यम्। तदानीम् अमानित्वादीनि ज्ञानसाधनानि अद्वेष्टृत्वादयः सद्गुणाश्च अलङ्कारवद् अनुवर्तन्ते। अतः अमानित्वम् इत्यस्य स एव अर्थः। अमानित्वम्, अदम्भित्वम्, अहिंसा, शान्ति इत्यादि ज्ञानसाधनानि यानि सन्ति, तेषामपि अनुवर्तनं भवति। यद्यपि अमानित्वं नाम अहङ्काररहितः भवति इत्यर्थः। यद्यपि इतः परं तस्य साध्यं किमपि नास्ति, साधनानाम् अपेक्षा नास्ति, तथापि तानि अनुवर्तन्ते। साधनानि अद्वेष्टृत्वादयः सद्गुणाः, पुनः अन्ये ये केऽपि सद्गुणाः सन्ति, तेषामपि अनुवृत्तिः भवति। अलङ्कारवत् अनुवर्तन्ते, तेषां वस्तुतः किमपि प्रयोजनं नास्ति, किमपि साध्यं नास्ति इति कारणात् साधनानामपि अपेक्षा नास्ति, तथापि तेषाम् अनुवृत्तिः भवति। तदुक्तम् उत्पन्नात्मावबोधस्य अद्वेष्टत्वादयो गुणाः अयत्नतो भवन्त्यस्य न तु साधनरूपिणः। अयत्नतः एव एतादृशगुणाः तस्मिन् अनुवर्तन्ते। अतः एतादृशः यः भवति, सः
जीवन्मुक्तः इत्युच्यते। किं बहुना? इदानीम् उपसंहारः क्रियते। अयं कश्चित् जीवन्मुक्तः देहयात्रा मात्रार्थम् इच्छा अनिच्छा परेच्छा प्रापितानि सुखदुःखलक्षणानि आरब्धफलानि अनुभवन् अंतःकरण आभासादीनाम् अवभासकः सन् तदवसाने प्रत्यगानंद परब्रह्मणि प्राणे लीने सति अज्ञान तत्कार्य संस्काराणामपि विनाशात् परम कैवल्यम् आनंदैकरसम् अखिल भेद प्रतिभासरहितम् अखंडं ब्रह्म अवतिष्ठते। पूर्वं सः केवलं देहयात्रा मात्रार्थं जीवति। यदि भोजनादिकं यदि न करोति तर्हि शरीरं न भवति। शरीरस्य यदि रोगादिकं भवति तर्हि प्रारब्धकर्मणः भोगः भवेत्। तदर्थं शरीरं भवेत्। भोगेनैव प्रारब्धकर्मणः क्षयः भवति। अतः तस्य इतोपि शरीरयात्रा अस्ति इति कारणात् सः भोजनादिकं करोति। अस्माकम् अन्येषाम् अज्ञानिनां यथा व्यवहारः भवति तद्वत् तस्यापि व्यवहारः भवति। किन्तु इच्छा अनिच्छा परेच्छा प्रापितानि सुखदुःखलक्षणानि आरब्धफलानि अनुभवन्। पूर्वं कदाचित् सः फलप्राप्तेच्छया एव कर्म कृतं स्यात् अथवा अनिच्छयापि कृतं स्यात्। यत्किमपि अस्ति तत् प्रारब्धकर्म इदानीं फलं ददाति। तत्सर्वमपि अयम् अनुभवति। पुनः अंतःकरण आभासादीनाम् अवभासकः सन् तदवसाने एतेषां सर्वेषां यदा अवसानं भवति प्रारब्धकर्मणः फलं भोगेन प्रारब्धकर्मणः यदा क्षयः भवति तदानीं प्रत्यगानंद परब्रह्मणि प्राणे लीने सति तदानीं सः मृतः इति लोकदृष्ट्या मृतः इत्युच्यते। सः अज्ञान तत्कार्य संस्काराणामपि विनाशात् परमकैवल्यशब्देन इदानीं विधेयः उच्यते। आनन्दैकरसम् अखिल वेद प्रतिभास रहितम् अखण्डं ब्रह्म अवतिष्ठते। अतः ततः परं देहः न भवति इति कारणात् विधेयमुक्तिः इत्युच्यते। इतः परं भोगः तस्य नास्ति। सः ब्रह्मण्येव लीनः भवति। अतः अंतःकरण इन्द्रिय शरीरादीनां सम्बन्धः ततः परं न भवति इति अत्र जीवन्मुक्तस्य पुनः यदा विधेयमुक्तिः भवति उभयोर्मध्ये एवं भेदः वर्तते। न तस्य प्राणा उत्क्रामन्ति अत्रैव समवलीयन्ते विमुक्तश्च विमुच्यते इत्यादि श्रुते। न तस्य यः कश्चित् विधेयः मोक्षं प्राप्नोति तस्य इत्यर्थः प्राणाः न उत्क्रामन्ति। प्राणाः यदि कश्चित् सामान्यः अज्ञानी कश्चित् मृतः भवति नाम तस्य स्थूलशरीरं नश्यति। यदा स्थूलशरीरं नश्यति तदानीं प्राणाः इन्द्रियाणि यानि सन्ति तानि शरीरं त्यक्त्वा गच्छन्ति। अतः तेषाम् उत्क्रमणं भवति। उत्क्रमणं नाम त्यक्त्वा गमनं। जीवः लोकान्तरं गच्छति कर्मफलानुसारेण। सः अन्यस्मिन् लोके कुत्रापि तस्य यत्र जन्म भवति सः गच्छति। तेन सह सूक्ष्मशरीरमपि गच्छति। पूर्वमुक्तमासीत् शरीरत्रयं भवति इति। स्थूलशरीरं, सूक्ष्मशरीरं, कारणशरीरम् इति। मरणम् इत्यस्य कः अर्थः? स्थूलशरीरस्य नाशः। अतः कश्चित् मृतः नाम तस्य स्थूलशरीरं नष्टमित्यर्थः। किन्तु सूक्ष्मशरीरं जीवेन सह भवति। सूक्ष्मशरीरेण सह सम्बन्धः सर्वदा भवति। यावत्पर्यन्तं मोक्षः न भवति तावत्पर्यन्तं सर्वदा सूक्ष्मशरीरं भवति। किन्तु स्थूलशरीराणि नश्यन्ति। एकं जन्म समाप्तं चेत् स्थूलशरीरं नष्टमित्यर्थः। पुनः सः नूतनं स्थूलशरीरं प्राप्नोति। किन्तु सूक्ष्मशरीरं तेन सह अनुवर्तते। पुनः कारणशरीरं नाम अज्ञानं तत्तु अस्ति एव। ब्रह्मज्ञानपर्यन्तमपि अज्ञानं सर्वदा भवति। एवं यदि अज्ञानी कश्चित् मृतः भवति तर्हि तस्य प्राणाः तेन सह गच्छन्ति। किन्तु अत्र अयं मुक्तः इति कारणात् इतः परम् अस्य जन्म नास्ति। अतः न तस्य मुक्तस्य ब्रह्मज्ञानिनः प्राणाः न उत्क्रामन्ति इति श्रुतिषु उच्यते। अत्रैव समवलीयन्ते। सर्वेषामपि लयः तदानीम् अत्रैव भवति। सर्वमपि ब्रह्मणि लीनं भवति। विमुक्तश्च विमुच्यते इत्यपि किञ्चित् श्रुतिवाक्यमस्ति। अत्र पुनः विमुक्तः विमुच्यते इत्युक्तं। तेन ज्ञायते पूर्वं सः जीवन्मुक्तः। इदानीं तस्य विधेयमुक्तिः भवति। विमुक्त एव पुनः विमुच्यते इति। एवम् अत्र
अन्तिमः अपि यः विषयः आसीत् सोऽपि समाप्तः। अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानमखिलाधारम् आश्रये भीष्टसिद्धये। अस्याः व्याख्यानमालायाः संयोजकाः डॉक्टर रणजित् तिवारी वर्याः। तैः कश्चन महान् सङ्कल्पः कृतः। 800 व्याख्यानमाला कर्तव्या इति महत् किञ्चित् कार्यं तैः क्रियमाणं वर्तते। ते एतादृशकार्यक्रमाणाम् आयोजने जनानां सङ्घटने च ते कुशलाः सन्ति। तेषां महान् अनुभवः वर्तते। अतः इयं व्याख्यानमालापि तेषां संयोजकत्वे सफला भवति। अस्मिन् महत्कर्मणि किञ्चित् योगदानं दातुं मामपि ते प्रेरितवन्तः। अत्र व्याख्यानं कर्तुम् अवसरमपि कल्पितवन्तः। अतः तेभ्यः अहं सन्दर्भेऽस्मिन् धन्यवादं समर्पयामि। एवमेव व्याख्यानमालायाः आधारभूताः कुमारभास्करवर्मा संस्कृतपुरातनाध्ययन विश्वविद्यालयस्य यशस्विनः कुलपतयः, शिक्षाविदः, प्रशासनदक्षाः आचार्याः प्रह्लाद जोशीवर्याः। ते अत्यन्तं क्रियाशीलाः, बहुषु कार्येषु व्यस्ताः सन्तः अपि प्रतिदिनम् अत्र कार्यक्रमे ते उपस्थिताः आसन्, अद्यापि उपस्थिताः सन्ति। तेषाम् उपस्थित्य मम उत्साहः वर्धितः। अतः सर्वदा ते मम विषये मधुरवचनानि अवदन्। तैः अहम् अनुगृहीतः। तेभ्यः अपि अहं कुलपतिवर्येभ्यः अपि धन्यवादान् समर्पयामि। एवमेव बहवः अन्येपि अध्यापकाः उपस्थिताः सन्ति। विशिष्य सर्वेपि छात्राः, प्रायः 50 संख्याकाः छात्राः प्रतिदिनं श्रद्धया श्रुतवन्तः। यद्यपि वेदान्तसारग्रन्थस्य सम्पूर्णस्य ग्रन्थस्य अध्यापनं 7 दिनेषु न भवति, किन्तु मया अत्र समयसीमापि वर्तते। मया पूर्वं 7 व्याख्यानानि क्रियन्ते इति उक्तमासीत्। तदनुसारेण अत्र वेगेन, कदाचित् वेगेन संक्षेपेण च ग्रन्थस्थान् विषयान् अत्र उपस्थापयितुं, सरलतया उपस्थापयितुं मया यत्नः विहितः। यदि छात्राः इतोपि जिज्ञासवः सन्ति तर्हि भवन्तः पुनः आरम्भतः एकवारं वेदान्तसारग्रन्थस्य अध्ययनं कुर्वन्तु। संस्कृतव्याख्यानानि अपि लभ्यन्ते, हिन्दीव्याख्यानानि अपि लभ्यन्ते। पुनः भवन्तः स्वयं ग्रन्थस्य अध्ययनं कुर्वन्तु। अतः छात्रेभ्यः अपि अभिनन्दनानि। शुभं भूयात्। धन्यवादाः। महोदयेभ्यः भूरि भूरि धन्यवादाः। इदानीम् अस्ति धन्यवादज्ञापनम्। धन्यवादज्ञापनं करिष्यति सर्वदर्शनविभागस्य छात्रा डिम्पी शर्मा। अहं डिम्पीम् अनुरुन्धे। नमः सर्वाभ्यः च। आदौ अहं धन्यवादं विज्ञापयामि। अद्य अस्मिन् कार्यक्रमे मुख्यवक्तारूपेण अस्ति केन्द्रीयसंस्कृतविश्वविद्यालयस्य एकलव्यपरिसरस्य वेदान्तविभागस्य अध्यापकः विद्वांसः डॉक्टर श्रीकर जी.एन. महाभागः महोदयेभ्यः अहं भूरि भूरि धन्यवादं विज्ञापयामि। तदनु अस्माभिः सह अस्माकं विश्वविद्यालयस्य कुलपतिवर्य अपि विराजमानः सन्ति। महोदयमपि अहं धन्यवादं विज्ञापयामि। अस्माभिः सह पुनः अस्मान् विभागस्य विभागाध्यक्षः अपि सन्ति।
मान्यः डॉक्टर रंजीत कुमार तिवारी महाभागः महोदयमपि धन्यवादं विज्ञापयामि। पुनः अस्माकं विश्वविद्यालयस्य नैक अध्यापकाः अपि अत्र संयोजिताः सन्ति। तेभ्यः अपि अहं धन्यवादं विज्ञापयामि। पुनः अद्य अस्मिन् कार्यक्रमे क्रमशः सञ्चालनं कृतवती अस्माकं अग्रजा माधुरिमा महोदयाः। माधुरिमा अग्रजायै अपि धन्यवादं विज्ञापयामि। पुनः मङ्गलाचरणं कृतवती आसीत् संगीता मम सहपाठिनी। संगीतायै अपि अहं धन्यवादं विज्ञापयामि। अन्तिमे सर्वेभ्यः शोधछात्रेभ्यः छात्रेभ्यः च धन्यवादं विज्ञाप्य अहम् अत्रैव समापयामि। नमो नमः। धन्यवादः महोदय। भवतां व्यस्ततम समयेषु किञ्चित् समयं निष्कास्य तत्र अस्माकं छात्राणां कृते वेदान्तसार सदृश प्रारम्भिक वेदान्त ज्ञातुं प्रारम्भिकशास्त्रस्य अध्यापनम् अत्यन्त सुबोधगम्य रूपेण सरलया भाषया अत्यन्त एतद् आनन्ददायकरूपेण कारितवन्तः सन्ति। तदर्थम् अहं स्वकीय विश्वविद्यालय पक्षतः विभागपक्षतः सर्वेषां छात्राणां पक्षतः सादरम् अभिनन्दनं ज्ञापयामि। भवतां अग्रे अपि वयं भवतां समक्षं गच्छामः। एतादृशविषयेषु कापि जिज्ञासा भवति, कारणं नार्त् ईस्ट् मध्ये भवन्तः एव महान्तः वेदान्तिनः सन्ति। तदर्थं पुनः एकवारं धन्यवादं ज्ञापयामि। पुनः एते सर्वदर्शन मंथन परिषदः छात्राः सन्ति, तेषां कृते अपि भूरि भूरि प्रशंसनम् अभिनन्दनं विज्ञापयामि। इदानीं कल्याणमन्त्रं वदिष्यति। का वदिष्यति? शान्तिमन्त्र। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। तस्मिन् अवसरे अहं स्वकीय कुलपति महोदयेभ्यः अपि तेषां सत्प्रेरणया उत्साहदानेनैव अस्माकम् एषः कार्यक्रमः चलति। एतद् यथा महोदयेन उक्तं, श्रीकर महोदयेन 800, इदानीं तु अधिकम् एव ज्ञायते। पूर्वं सङ्कल्पसमये न्यूनम् इति ज्ञातं। महोदयाः प्रतिदिनम् आगच्छन्ति, महोदयाः व्यस्ताः सन्ति, मार्गे सन्ति, तथापि अत्र सम्पूर्णव्याख्यानस्य श्रवणं प्रतिदिनं कुर्वन्ति, अस्माकम् उत्साहं ददाति। तदर्थं कुलपतिमहोदयानां कृते अपि अहं कृतज्ञताज्ञापनं करोमि। तत्र अस्माकं विभागीय छात्रा अस्ति लोपामुद्रा गोस्वामी, सापि सूक्ष्मतया मङ्गलाचरणं करिष्यति, कथं सञ्चालनम् इत्यादि सर्वं विषयं पश्यति। अतिथि अध्यापकः अस्ति अस्माकं लिराज काफ्ले, शोधछात्राः सन्ति पुलकः, पूर्वछात्रा हरिप्रसन्न जीमी डेका इत्यादीनां सर्वेषां कृते तत्र अभिनन्दनं ज्ञापयामि। धन्यवादः। नमस्ते। अन्य किमपि कोऽपि पृच्छति वा? कापि जिज्ञासा किमपि वक्तुम् इच्छन्ति चेत् वक्तुं शक्नोति। विराज किमपि वक्तुम् इच्छति स्म? आचार्यः एतावता तु तत्र तथा जिज्ञासा तथा नास्ति। यदा सम्यक् रूपेण ग्रन्थस्य पुनः एकवारम् अध्ययनं करोमि तथा एव जिज्ञासा उत्पद्यते।
आचार्यै तु अतीव सुष्ठुशैल्या तत्र ये प्रश्नाः अपि भवितुम् अर्हन्ति तेषां प्रश्नानामपि निराकरणं विधाय एव अस्मान् पाठदानं तत्र कृतवन्तः आचार्यैः। ततः तथा इदानीं तु तथा जिज्ञासा नास्ति। अतः एकवारं पुनः सम्यक् रूपेण ग्रन्थस्य अध्ययनं यदा करोमि तथा जिज्ञासा उत्पद्यते तथा तदा पुराण इतिहास विभागस्य अस्माकं विभागाध्यक्ष विवेक महोदय तस्य एतद् ईमेल ID स्वीकृत्य अहम् एतत् प्रतिदिनं करोमि, मध्ये मध्ये सः अपि करोति। सः अपि किञ्चित् वक्तुम् इच्छति चेत् वक्तुं शक्नोति। लोपामुद्रा अपि किञ्चित् इच्छति चेत् वदतु, छात्राः अपि वक्तुं शक्नुवन्ति अल्पशब्देषु। नमो नमः। महोदयः बहु सम्यक्तया पाठदानं कृतवान्। महोदयेभ्यः भूरि भूरि धन्यवादाः। इतोपि यदि जिज्ञासाः भविष्यन्ति तर्हि अवश्यं वयं प्रक्षामः। पुनः एकवारम् आन्लैन् माध्यमेन अपि वयं पठिष्यामः इति चिन्तयामि। आचार्यः पुनः एकवारं धन्यवादान् विज्ञापयामि। नमो नमः आचार्य। अस्तु अस्तु, धन्यवादः महोदय, नमस्कारः। धन्यवादः सर्वेभ्यः, प्रणामाः।